भवाय च भवाय नमो नमो भवाय च भवाय भवाय च रुद्राय रुद्राय च भवाय भवाय च रुद्राय रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय रुद्राय च नमो नमश्च रुद्राय रुद्राय च नमः नमो नमश्च नमः सर्वाय सर्वाय नमश्च नमः सर्वाय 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 नमो नमः सर्वाय च सर्वाय नमो नमः सर्वाय च सर्वाय सर्वाय पशुपतये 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 च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमश्च पशुपतये पशुपतये च नमः पशुपतये पशुपतये नमो नमश्च नमो नीलग्रीवाय नीलग्रीवाय नमश्च नमो नीलग्रीवाय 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 नमो नमो नीलग्रीवाय च नीलग्रीवाय नमो नमो नीलग्रीवाय च नीलग्रीवाय च नीलग्रीवाय नीलग्रीवाय च शितिकण्ठाय शितिकण्ठाय च नीलग्रीवाय नीलग्रीवाय च शितिकण्ठाय नीलग्रीवाय च नीलग्रीवाय शितिकण्ठाय शितिकण्ठाय च शितिकण्ठाय च शितिकण्ठाय च शितिकण्ठाय च शितिकण्ठाय च शितिकण्ठाय शितिकण्ठाय च नमो नमश्च शितिकण्ठाय शितिकण्ठाय च नमः शितिकण्ठायेति शितिकण्ठाय नमश्च नमः कपर्दिने कपर्दिने नमश्च नमः कपर्दिने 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 नमो नमः कपर्दिने च कपर्दिने नमो नमः कपर्दिने च कपर्दिने च कपर्दिने कपर्दिने च व्युक्तकेशाय व्युक्तकेशाय च कपर्दिने कपर्दिने च व्युक्तकेशाय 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 च व्युक्तकेशाय च व्युक्तकेशाय च व्युक्तकेशाय च व्युक्तकेशाय च व्युक्तकेशाय व्युक्तकेशाय च नमो नमश्च व्युक्तकेशाय व्युक्तकेशाय च नमः व्युक्तकेशाय व्युक्तकेशाय नमो नमश्च नमः सहस्राक्षाय सहस्राक्षाय नमश्च नमः सहस्राक्षाय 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 नमो नमः सहस्राक्षाय च सहस्राक्षाय नमो नमः सहस्राक्षाय च सहस्राक्षाय च सहस्राक्षाय सहस्राक्षाय च शतधन्वने शतधन्वने च सहस्राक्षाय सहस्राक्षाय च शतधन्वने सहस्राक्षायेति सहस्र अक्षाय शतधन्वने शतधन्वने च शतधन्वने च शतधन्वने च शतधन्वने च शतधन्वने च शतधन्वने शतधन्वने च नमो नमश्च शतधन्वने शतधन्वने च नमः शतधन्वन इति शतधन्वने नमश्च नमो गिरिशाय गिरिशाय नमश्च नमो गिरिशाय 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 नमो नमो गिरिशाय च गिरिशाय नमो नमो गिरिशाय च गिरिशाय गिरिशाय च शिपिविष्टाय शिपिविष्टाय च गिरिशाय गिरिशाय च शिपिविष्टाय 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 च शिपिविष्टाय च शिपिविष्टाय च शिपिविष्टाय च शिपिविष्टाय शिपिविष्टाय च नमो नमश्च शिपिविष्टाय शिपिविष्टाय च नमः शिपिविष्टायेति शिपिविष्टाय नमो नमश्च नमो मेढुष्टमाय मेढुष्टमाय नमश्च नमो मेढुष्टमाय मेढष्टमाय मेढष्टमाय नमो नमो मेढष्टमाय च मेढष्टमाय नमो नमो मेढष्टमाय च मेढुष्टमाय च मेढुष्टमाय मेढुष्टमाय चेषुमते च मेढुष्टमाय मेढुष्टमाय चेषुमते मेढष्टमायेति मेढुः तमाय इषुमते च चेषुमते च चेषुमते च चेषुमते च चेषुमत इषुमते च नमो नमश्चेषुमत इषुमते च नमः नमो नमश्च च नमो ह्रस्वाय ह्रस्वाय नमश्च च नमो ह्रस्वाय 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 नमो नमो ह्रस्वाय च ह्रस्वाय नमो नमो ह्रस्वाय च ह्रस्वाय च ह्रस्वाय ह्रस्वाय च वामनाय वामनाय च ह्रस्वाय ह्रस्वाय च वामनाय वामनाय च वामनाय च वामनाय च वामनाय च वामनाय वामनाय च नमो नमश्च वामनाय वामनाय च नमः नमश्च नमो बृहते बृहते नमश्च नमो बृहते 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 नमो नमो बृहते च बृहते नमो नमो बृहते च बृहते बृहते च वर्षीयसे वर्षीयसे च बृहते बृहते च वर्षीयसे वर्षीयसे च वर्षीयसे च वर्षीयसे च वर्षीयसे च वर्षीयसे वर्षीयसे च नमो नमश्च वर्षीयसे वर्षीयसे च नमः नमश्च नमो
वृद्धाय वृद्धाय नमश्च नमो वृद्धाय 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 नमो नमो वृद्धाय च वृद्धाय नमो नमो वृद्धाय च वृद्धाय वृद्धाय च संवृद्धने संवृद्धने च वृद्धाय वृद्धाय च संवृद्धने संवृद्धने च संवृद्धने च संवृद्धने च संवृद्धने च संवृद्धने च संवृद्धने समृद्धने च नमो नमश्च समृद्धने समृद्धने च नमः समृद्धने नमो नमश्च नमो अग्रियायाग्रियाय नमश्च नमो अग्रियाय अग्रियायाग्रियाय नमो नमो अग्रियाय च चाग्रियाय नमो नमो अग्रियाय च चाग्रियायाग्रियाय च प्रथमाय प्रथमाय चाग्रियायाग्रियाय च प्रथमाय प्रथमाय च प्रथमाय च प्रथमाय च प्रथमाय च प्रथमाय प्रथमाय च नमो नमश्च प्रथमाय प्रथमाय च नमः नमश्च च नम आशव आशवे नमश्च च नम आशवे आशव आशवे नमो नमः आशवे च चाशवे नमो नमः आशवे च आशवे च चाशव आशवे चाजिराय जिराय चाशव आशवे चाजिराय जिराय जिराय च जिराय च जिराय च जिराय च जिराय जिराय च नमो नमश्चाजिराय जिराय च नमः शीघ्रियाय शीघ्रियाय नमश्च नमः शीघ्रियाय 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 नमो नमः शीघ्रियाय च शीघ्रियाय नमो नमः शीघ्रियाय च शीघ्रियाय च शीघ्रियाय शीघ्रियाय च शीघ्राय शीघ्राय च शीघ्रियाय शीघ्रियाय च शीघ्राय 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 च शीघ्राय च शीघ्राय च शीघ्राय च शीघ्राय च शीघ्राय शीघ्राय च नमो नमश्च शीघ्राय शीघ्राय च नमः नमश्च च नम ऊर्म्यायोर्म्याय नमश्च च नम ऊर्म्याय ऊर्म्यायोर्म्याय नमो नम ऊर्म्याय च चोर्म्याय नमो नम ऊर्म्याय च ऊर्म्याय च चोर्म्यायोर्म्याय चावस्वन्यायावस्वन्याय चोर्म्यायोर्म्याय चावस्वन्याय चावस्वन्यायावस्वन्याय च चावस्वन्याय च चावस्वन्याय च चावस्वन्याय च न्याय च चावस्वन्यायावस्वन्याय च नमो नमश्चावस्वन्यायावस्वन्याय च नमः स्वन्यायेत्यवस्वन्याय नमश्च च नमः स्रोतस्याय स्रोतस्याय नमश्च च नमः स्रोतस्याय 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 नमो नमः स्रोतस्याय च स्रोतस्याय नमो नमः स्रोतस्याय च स्रोतस्याय स्रोतस्याय च द्वीप्याय द्वीप्याय च स्रोतस्याय स्रोतस्याय च द्वीप्याय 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 च द्वीप्याय च द्वीप्याय च द्वीप्याय च द्वीप्याय च द्वीप्याय द्वीप्याय च ज्येष्ठाय ज्येष्ठाय नमो नमः ज्येष्ठाय च ज्येष्ठाय नमो नमः ज्येष्ठाय च ज्येष्ठाय च ज्येष्ठाय ज्येष्ठाय च कनिष्ठाय कनिष्ठाय च ज्येष्ठाय ज्येष्ठाय च कनिष्ठाय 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 च कनिष्ठाय च कनिष्ठाय च कनिष्ठाय च कनिष्ठाय च कनिष्ठाय कनिष्ठाय च नमो नमश्च कनिष्ठाय कनिष्ठाय च नमः नमश्च च नमः पूर्वजाय पूर्वजाय नमश्च च नमः पूर्वजाय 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 नमो नमः पूर्वजाय च पूर्वजाय नमो नमः पूर्वजाय च पूर्वजाय च पूर्वजाय पूर्वजाय च परजाय परजाय च पूर्वजाय पूर्वजाय च परजाय पूर्वजायेति पूर्वजाय परजाय परजाय च परजाय च परजाय च परजाय च परजाय च परजाय परजाय च नमो नमश्च परजाय परजाय च नमः नमो नमश्च नमो मध्यमाय मध्यमाय नमश्च नमो मध्यमाय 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 नमो नमः मध्यमाय च मध्यमाय नमो नमः मध्यमाय च मध्यमाय मध्यमाय चापगल्भाय पगल्भाय च मध्यमाय मध्यमाय चापगल्भाय पगल्भाय च चापगल्भाय च चापगल्भाय च चापगल्भाय च पगल्भाय च चापगल्भाय पगल्भाय च नमो नमश्चापगल्भाय पगल्भाय च नमः गल्भाय नमो नमश्च नमो जघन्याय जघन्याय नमश्च नमो जघन्याय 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 नमो नमो जघन्याय जघन्याय नमो नमो जघन्याय च घन्याय जघन्याय जघन्याय च बुद्धिजाय बुद्धिजाय जघन्याय जघन्याय च बुद्धिजाय बुद्धियाय बुद्धियाय
बुद्धियाय च बुद्धियाय च बुद्धियाय च बुद्धियाय च बुद्धियाय च नमो नमश्च बुद्धियाय बुद्धियाय च नमः नमश्च नमः सौभ्याय सौभ्याय नमश्च नमः सौभ्याय सौभ्याय नमो नमः सौभ्याय च सौभ्याय नमो नमः सौभ्याय च सौभ्याय च सौभ्याय सौभ्याय च प्रतिसर्याय प्रतिसर्याय च सौभ्याय सौभ्याय च प्रतिसर्याय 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 च प्रतिसर्याय च प्रतिसर्याय च प्रतिसर्याय च प्रतिसर्याय प्रतिसर्याय च नमो नमश्च प्रतिसर्याय प्रतिसर्याय च नमः सत्यादेवि प्रतिसर्याय नमश्च नमो याम्याय याम्याय नमश्च नमो याम्याय याम्याय नमो नमो याम्याय च याम्याय नमो नमो याम्याय च याम्याय च याम्याय याम्याय च क्षेम्याय क्षेम्याय च याम्याय याम्याय च क्षेम्याय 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 च क्षेम्याय च क्षेम्याय च क्षेम्याय च क्षेम्याय च क्षेम्याय क्षेम्याय च नमो नमश्च क्षेम्याय क्षेम्याय च नमः नमश्च नमः भर्याय नमश्च नमः भर्याय भर्याय नमो नमः भर्याय च भर्याय नमो नमः भर्याय च भर्याय च भर्याय भर्याय च खल्याय खल्याय च भर्याय भर्याय च खल्याय खल्याय च खल्याय च खल्याय च खल्याय च खल्याय च खल्याय खल्याय च नमो नमश्च खल्याय खल्याय च नमः नमश्च नमः श्लोक्याय श्लोक्याय नमश्च नमः श्लोक्याय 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 नमो नमः श्लोक्याय च श्लोक्याय नमो नमः श्लोक्याय च श्लोक्याय च श्लोक्याय श्लोक्याय चावसान्याय अवसान्याय च श्लोक्याय श्लोक्याय चावसान्याय अवसान्याय अवसान्याय च चावसान्याय च चावसान्याय च चावसान्याय च अवसान्याय च चावसान्याय अवसान्याय च नमो नमश्चावसान्याय अवसान्याय च नमः सान्याय नमश्च नमो वन्याय वन्याय नमश्च नमो वन्याय वन्याय नमो नमो वन्याय च वन्याय नमो नमो वन्याय च वन्याय च वन्याय वन्याय च कक्ष्याय कक्ष्याय च वन्याय वन्याय च कक्ष्याय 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 च कक्ष्याय च कक्ष्याय च कक्ष्याय च कक्ष्याय कक्ष्याय च नमो नमश्च कक्ष्याय कक्ष्याय च नमः नमश्च नमः श्रवाय श्रवाय नमश्च नमः श्रवाय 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 नमो नमः श्रवाय च श्रवाय नमो नमः श्रवाय च श्रवाय श्रवाय च प्रतिश्रवाय प्रतिश्रवाय च श्रवाय श्रवाय च प्रतिश्रवाय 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 च प्रतिश्रवाय च प्रतिश्रवाय च प्रतिश्रवाय च श्रवाय च प्रतिश्रवाय प्रतिश्रवाय च नमो नमश्च प्रतिश्रवाय प्रतिश्रवाय च नमः श्रवायेति प्रतिश्रवाय नमश्च नमः आशुषेणाय आशुषेणाय नमश्च नमः आशुषेणाय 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 नमो नमः आशुषेणाय च चाशुषेणाय नमो नमः आशुषेणाय च आशुषेणाय च चाशुषेणाय आशुषेणाय चाशुरथाय आशुरथाय चाशुषेणाय आशुषेणाय चाशुरथाय आशुषेणायेत्याशु सेनाय आशुरथाय आशुरथाय च चाशुरथाय च चाशुरथाय च चाशुरथाय च आशुरथाय च चाशुरथाय आशुरथाय च नमो नमः चाशुरथाय आशुरथाय च नमः आशुरथायेत्याशुरथाय नमश्च नमः शूराय शूराय नमश्च नमः शूराय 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 नमो नमः शूराय च शूराय नमो नमः शूराय च शूराय च शूराय शूराय भिन्दते भिन्दते च शूराय शूराय चावभिन्दते भिन्दते भिन्दते च चावभिन्दते च चावभिन्दते च चावभिन्दते च भिन्दते च चावभिन्दते भिन्दते च नमो नमश्चावभिन्दते भिन्दते च नमः भिन्दते इत्यव भिन्दते नमश्च नमो भर्मिणे भर्मिणे नमश्च नमो भर्मिणे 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 नमो नमो भर्मिणे च भर्मिणे नमो नमो भर्मिणे च भर्मिणे भर्मिणे च वरोचिने वरोचिने च भर्मिणे भर्मिणे च वरोचिने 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 च वरोचिने च वरोचिने च वरोचिने च वरोचिने च नमो नमश्च वरोचिने वरोचिने च नमः नमश्च
नमो बिल्मिने बिल्मिने नमश्च नमो बिल्मिने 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 नमो नमो बिल्मिने च बिल्मिने नमो नमो बिल्मिने च बिल्मिने बिल्मिने च कवचिने कवचिने च बिल्मिने बिल्मिने च कवचिने कवचिने च कवचिने च कवचिने च कवचिने च कवचिने कवचिने च नमो नमश्च कवचिने कवचिने च नमः नमश्च नमः श्रुताय श्रुताय नमश्च नमः श्रुताय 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 नमो नमः श्रुताय च श्रुताय नमो नमः श्रुताय च श्रुताय श्रुताय च श्रुतसेनाय श्रुतसेनाय च श्रुताय श्रुताय च श्रुतसेनाय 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 च श्रुतसेनाय च श्रुतसेनाय च श्रुतसेनाय च सेनाय च श्रुतसेनाय श्रुतसेनाय च सेनायेति श्रुता सेनाय नमो नमो दन्दभ्याय च दन्दभ्याय नमो नमो दन्दभ्याय च दुन्दभ्याय चाहनन्याय हनन्याय च दुन्दभ्याय दुन्दभ्याय चाहनन्याय हनन्याय हनन्याय च चाहनन्याय च चाहनन्याय च चाहनन्याय च हनन्याय च चाहनन्याय हनन्याय च नमो नमश्चाहनन्याय हनन्याय च नमः हनन्यायेत्या हनन्याय नमश्च नमो धृष्णवे धृष्णवे नमश्च नमो धृष्णवे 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 नमो नमो धृष्णवे च धृष्णवे नमो नमो धृष्णवे च धृष्णवे धृष्णवे च प्रवृषाय प्रवृषाय च धृष्णवे धृष्णवे च प्रवृषाय प्रमृषाय प्रमृषाय च प्रमृषाय च प्रमृषाय च प्रमृषाय च प्रवृषाय प्रवृषाय च नमो नमश्च प्रवृषाय प्रवृषाय च नमः प्रमृषाय नमश्च नमो दूताय दूताय नमश्च नमो दूताय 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 नमो नमो दूताय च दूताय नमो नमो दूताय च दूताय दूताय च प्रहिताय प्रहिताय च दूताय दूताय च प्रहिताय प्रहिताय च प्रहिताय च प्रहिताय च प्रहिताय च प्रहिताय प्रहिताय च नमो नमश्च प्रहिताय प्रहिताय च नमः नमश्च नमो निषङ्गिने निषङ्गिने नमश्च नमो निषङ्गिने निषङ्गिणे निषङ्गिणे नमो नमो निषङ्गिणे च निषङ्गिणे नमो नमो निषङ्गिणे च निषङ्गिने निषङ्गिने चेषु धिमते धिमते च निषङ्गिने निषङ्गिने चेषु धिमते निषङ्गिने निषङ्गिने धिमतेषु धिमते च चेषु धिमते च चेषु धिमते च चेषु धिमते च चेषु धिमत इषु धिमते च नमो नमश्चेषु धिमत इषु धिमते च नमः नमो नमश्च नमस्तीक्ष्णेषवे तीक्ष्णेषवे नमश्च नमस्तीक्ष्णेषवे तीक्ष्णेषवे तीक्ष्णेषवे नमो नमस्तीक्ष्णेषवे च तीक्ष्णेषवे नमो नमस्तीक्ष्णेषवे च तीक्ष्णेषवे च तीक्ष्णेषवे तीक्ष्णेषवे च जुधिन आजुधिने च तीक्ष्णेषवे तीक्ष्णेषवे च जुधिने तीक्ष्णेषव इति तीक्ष्ण इषवे जुधिन आजुधिने च चाजुधिने च चाजुधिने च चाजुधिने च आजुधिने च चाजुधिन आजुधिने च नमो नमश्चाजुधिन आजुधिने च नमः नमो नमश्च नमः स्वायुधाय स्वायुधाय नमश्च नमः स्वायुधाय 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 नमो नमः स्वायुधाय च स्वायुधाय नमो नमः स्वायुधाय च स्वायुधाय स्वायुधाय च सुधन्वने सुधन्वने च स्वायुधाय स्वायुधाय च सुधन्वने आयुधायेति सु आयुधाय सुधन्वने सुधन्वने च सुधन्वने च सुधन्वने च सुधन्वने च सुधन्वने सुधन्वने च नमो नमश्च सुधन्वने सुधन्वने च नमः सुधन्वन इति सुधन्वने नमश्च नमः श्रुत्याय श्रुत्याय नमश्च नमः श्रुत्याय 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 नमो नमः श्रुत्याय च श्रुत्याय नमो नमः श्रुत्याय च श्रुत्याय श्रुत्याय च पथ्याय पथ्याय च श्रुत्याय श्रुत्याय च पथ्याय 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 च पथ्याय च पथ्याय च पथ्याय च पथ्याय पथ्याय च नमो नमश्च पथ्याय पथ्याय च नमः नमश्च नमः काट्याय काट्याय नमश्च नमः काट्याय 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 नमो नमः काट्याय च काट्याय नमो नमः काट्याय
काट्याय च काट्याय काट्याय च दीप्याय दीप्याय च काट्याय काट्याय च दीप्याय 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 च दीप्याय च दीप्याय च दीप्याय च दीप्याय दीप्याय च नमो नमश्च दीप्याय दीप्याय च नमः नमस्ते च नमः सोद्याय सोद्याय नमस्ते च नमः सोद्याय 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 नमो नमः सोद्याय च सोद्याय नमो नमः सोद्याय च सोद्याय च सोद्याय सोद्याय च सरस्याय सरस्याय च सोद्याय सोद्याय च सरस्याय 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 च सरस्याय च सरस्याय च सरस्याय च सरस्याय च सरस्याय सरस्याय च नमो नमश्च सरस्याय सरस्याय च नमः नमश्च नमो नाद्याय नाद्याय नमश्च नमो नाद्याय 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 नमो नमो नाद्याय च नाद्याय नमो नमो नाद्याय च नाद्याय च नाद्याय नाद्याय च वैशन्ताय वैशन्ताय च नाद्याय नाद्याय च वैशन्ताय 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 च वैशन्ताय च वैशन्ताय च वैशन्ताय च वैशन्ताय च वैशन्ताय वैशन्ताय च नमो नमश्च वैशन्ताय वैशन्ताय च नमः नमश्च नमः कोप्याय कोप्याय नमश्च नमः कोप्याय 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 नमो नमः कोप्याय च कोप्याय नमो नमः कोप्याय च कोप्याय च कोप्याय कोप्याय च भट्याय भट्याय च कोप्याय कोप्याय च भट्याय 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 च भट्याय च भट्याय च भट्याय च भट्याय च भट्याय भट्याय च नमो नमश्च भट्याय भट्याय च नमः नमो वश्याय वश्याय नमश्च नमो वश्याय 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 नमो नमो वश्याय च वश्याय नमो नमो वश्याय च वश्याय च वश्याय वश्याय च वश्याय वश्याय च वश्याय वश्याय च वश्याय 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 च वश्याय च वश्याय च वश्याय च वश्याय च वश्याय वश्याय च नमो नमश्च वश्याय वश्याय च नमः नमश्च नमो मेघ्याय मेघ्याय नमश्च नमो मेघ्याय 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 नमो नमो मेघ्याय च मेघ्याय नमो नमो मेघ्याय च मेघ्याय च मेघ्याय मेघ्याय च विद्युत्याय विद्युत्याय च मेघ्याय मेघ्याय च विद्युत्याय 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 च विद्युत्याय च विद्युत्याय च विद्युत्याय च विद्युत्याय विद्युत्याय च नमो नमश्च विद्युत्याय विद्युत्याय च नमः विद्युत्यायेति विद्युत्याय नमश्च नम ईध्रियाय ध्रियाय नमश्च नम ईध्रियाय ध्रियाय नमो नम ईध्रियाय च ध्रियाय नमो नम ईध्रियाय च क्षेत्रियाय ध्रियाय च तप्याय तप्याय क्षेत्रियाय ध्रियाय च तप्याय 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 च तप्याय च तप्याय च तप्याय च तप्याय च तप्याय तप्याय च नमो नमश्च तप्याय तप्याय च नमः तप्यायेत्या तप्याय नमश्च नमो वात्याय वात्याय नमश्च नमो वात्याय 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 नमो नमो वात्याय च वात्याय नमो नमो वात्याय च वात्याय च वात्याय वात्याय च रेश्म्याय रेश्म्याय च वात्याय वात्याय च रेश्म्याय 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 च रेश्म्याय च रेश्म्याय च रेश्म्याय च रेश्म्याय च रेश्म्याय रेश्म्याय च नमो नमश्च रेश्म्याय रेश्म्याय च नमः नमश्च नमो वास्तव्याय वास्तव्याय नमश्च नमो वास्तव्याय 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 नमो नमो वास्तव्याय च वास्तव्याय नमो नमो वास्तव्याय च वास्तव्याय च वास्तव्याय वास्तव्याय च वास्तवाय वास्तवाय च वास्तव्याय वास्तव्याय च वास्तवाय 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 च वास्तवाय च वास्तवाय च वास्तवाय च वास्तवाय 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 च वास्तवायेति वास्तुपाय सोमाय नमो नमः सोमाय च सोमाय नमो नमः सोमाय च सोमाय च सोमाय सोमाय च रुद्राय रुद्राय च सोमाय सोमाय च रुद्राय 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 च रुद्राय च रुद्राय च रुद्राय च रुद्राय रुद्राय च नमो नमश्च रुद्राय रुद्राय च नमः नमश्च नमस्ता
ताम्राय ताम्राय नमस्य च नमस्ताम्राय ताम्राय ताम्राय नमो नमस्ताम्राय च ताम्राय नमो नमस्ताम्राय च ताम्राय च ताम्राय ताम्राय चारुणाय रुणाय च ताम्राय ताम्राय चारुणाय रुणाय रुणाय च चारुणाय च चारुणाय च चारुणाय च रुणाय च चारुणाय रुणाय च नमो नमश्चारुणाय रुणाय च नमः नमश्च नमः शङ्गाय शङ्गाय नमश्च नमः शङ्गाय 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 नमो नमः शङ्गाय च शङ्गाय नमो नमः शङ्गाय च शङ्गाय शङ्गाय च पशुपतये पशुपतये च शङ्गाय शङ्गाय च पशुपतये पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमश्च पशुपतये पशुपतये च नमः पशुपतये उग्राय उग्राय नमश्च नम उग्राय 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 नमो नम उग्राय च चोग्राय नमो नम उग्राय च उग्राय उग्राय च भीमाय भीमाय चोग्राय उग्राय च भीमाय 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 च भीमाय च भीमाय च भीमाय च भीमाय च भीमाय भीमाय च नमो नमश्च भीमाय भीमाय च नमः नमश्च नमो अग्रे वधाय अग्रे वधाय नमश्च नमो अग्रे वधाय अग्रे वधाय अग्रे वधाय नमो नमो अग्रे वधाय च चाग्रे वधाय नमो नमो अग्रे वधाय च वधाय च चाग्रे वधाय अग्रे वधाय च दूरे वधाय चाग्रे वधाय अग्रे वधाय च दूरे वधाय वधायेत्यग्रे वधाय दूरे वधाय दूरे वधाय च दूरे वधाय च दूरे वधाय च दूरे वधाय च वधाय च दूरे वधाय दूरे वधाय च नमो नमश्च दूरे वधाय च नमः वधायेति दूरे वधाय नमो नमश्च नमो हन्त्रे हन्त्रे नमश्च नमो हन्त्रे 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 नमो नमो हन्त्रे च हन्त्रे नमो नमो हन्त्रे च हन्त्रे हन्त्रे च हनीयसे हनीयसे च हन्त्रे हन्त्रे च हनीयसे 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 च हनीयसे च हनीयसे च हनीयसे च हनीयसे हनीयसे च नमो नमश्च हनीयसे हनीयसे च नमः नमो नमश्च नमो वृक्षेभ्यः वृक्षेभ्यो नमश्च नमो वृक्षेभ्यः वृक्षेभ्यो वृक्षेभ्यो नमो नमो वृक्षेभ्यो हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो नमो नमो वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमो नमो हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमः हरिकेशेभ्यो नमो नमो हरिकेशेभ्यो हरिकेशेभ्यो नमस्ताराय ताराय नमो हरिकेशेभ्यो हरिकेशेभ्यो नमस्ताराय हरिकेशेभ्य इति हरिकेशेभ्यः नमस्ताराय ताराय नमो नमस्ताराय नमो नमस्ताराय नमो नमस्ताराय नमः नमो नमस्ताराय ताराय नमः शम्भवे शम्भवे नमस्ताराय ताराय नमः शम्भवे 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 नमो नमः शम्भवे च शम्भवे नमो नमः शम्भवे च शम्भवे च शम्भवे शम्भवे च मयो भवे च शम्भवे शम्भवे च मयो भवे शम्भव इति शम्भवे मयो भवे च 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 नमो नमश्च मयो भवे च नमः भव इति मयः भवे नमश्च नमः शङ्कराय शङ्कराय नमश्च नमः शङ्कराय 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 नमो नमः शङ्कराय च शङ्कराय नमो नमः शङ्कराय च शङ्कराय शङ्कराय च मयस्कराय मयस्कराय च शङ्कराय शङ्कराय च मयस्कराय शङ्करायेति शङ्कराय मयस्कराय मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय मयस्कराय च नमो नमश्च मयस्कराय मयस्कराय च नमः मयस्करायेति मयः कराय नमो नमश्च नमः शिवाय शिवाय नमश्च नमः शिवाय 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 नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय शिवाय च शिवतराय शिवतराय च शिवाय शिवाय च शिवतराय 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 च शिवतराय च शिवतराय च शिवतराय च शिवतराय च
शिवतराय शिवतराय च नमो नमस्ते शिवतराय शिवतराय च नमः शिवतरायेति शिवतराय नमस्ते च नमस्तीर्थ्याय तीर्थ्याय नमस्ते च नमस्तीर्थ्याय नमस्तेर्थ्याय तीर्थ्याय नमो नमस्तेर्थ्याय च तीर्थ्याय नमो नमस्तेर्थ्याय च तीर्थ्याय च तीर्थ्याय तीर्थ्याय च कूल्याय कूल्याय च तीर्थ्याय तीर्थ्याय च कूल्याय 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 च कूल्याय च कूल्याय च कूल्याय च कूल्याय च कूल्याय कूल्याय च नमो नमश्च कूल्याय कूल्याय च नमः नमस्ते च नमः पाद्याय पाद्याय नमस्ते च नमः पाद्याय पार्याय पार्याय नमो नमः पार्याय च पार्याय नमो नमः पार्याय च पाद्याय च पाद्याय पाद्याय च पाद्याय पाद्याय च पाद्याय पाद्याय च पाद्याय पार्याय पार्याय च पार्याय च पार्याय च पार्याय च पाद्याय च पाद्याय पाद्याय च नमो नमश्च पाद्याय पाद्याय च नमः नमश्च नमः प्रतरणाय प्रतरणाय नमश्च नमः प्रतरणाय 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 नमो नमः प्रतरणाय च प्रतरणाय नमो नमः प्रतरणाय च प्रतरणाय प्रतरणाय चोत्तरणायोत्तरणाय च प्रतरणाय प्रतरणाय चोत्तरणाय प्रतरणायेति प्रतरणाय उत्तरणायोत्तरणाय च चोत्तरणाय च चोत्तरणाय च चोत्तरणाय च उत्तरणाय च चोत्तरणायोत्तरणाय च नमो नमश्चोत्तरणायोत्तरणाय च नमः उत्तरणाय नमस्ते च नम आतार्याय तार्याय नमस्ते च नम आतार्याय आतार्याय तार्याय नमो नमः आतार्याय च चातार्याय नमो नमः आतार्याय च तार्याय च तार्याय तार्याय च लात्याय लात्याय च तार्याय तार्याय च लात्याय षष्ट्याय षष्ट्याय नमस्ते नमः षष्ट्याय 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 नमो नमः षष्ट्याय च षष्ट्याय नमो नमः षष्ट्याय च षष्ट्याय षष्ट्याय च फेन्याय फेन्याय च षष्ट्याय षष्ट्याय च फेन्याय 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 च फेन्याय च फेन्याय च फेन्याय च फेन्याय च फेन्याय फेन्याय च नमो नमश्च फेन्याय फेन्याय च नमः नमस्ते नमस्ते गत्याय सिगत्याय नमस्ते नमस्ते गत्याय नमस्ते गत्याय सिगत्याय नमो नमस्ते गत्याय च सिगत्याय नमो नमस्ते गत्याय च गत्याय च सिगत्याय सिगत्याय च प्रभात्याय प्रभात्याय च सिगत्याय सिगत्याय च प्रभात्याय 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 च प्रभात्याय च प्रभात्याय च प्रभात्याय च प्रभात्याय च प्रभात्याय प्रभात्याय च प्रभात्यायेति प्रभात्याय चेति च नमो नमः हिरण्याय च चैरण्याय नमो नमः हिरण्याय च हिरण्याय च चैरण्याय हिरण्याय च प्रपत्स्याय प्रपत्स्याय चैरण्याय हिरण्याय च प्रपत्स्याय प्रपत्स्याय च प्रपत्स्याय च प्रपत्स्याय च प्रपत्स्याय च प्रपत्स्याय च प्रपत्स्याय प्रपत्स्याय च नमो नमश्च प्रपत्स्याय प्रपत्स्याय च नमः प्रपत्स्यायेति प्रपत्स्याय नमो नमश्च नमः किगुंशिलाय किगुंशिलाय नमश्च नमः किगुंशिलाय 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 नमो नमः किगुंशिलाय च किगुंशिलाय नमो नमः किगुंशिलाय च किगुंशिलाय च किगुंशिलाय किगुंशिलाय च क्षयनाय क्षयनाय च किगुंशिलाय किगुंशिलाय च क्षयनाय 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 च क्षयनाय च क्षयनाय च क्षयनाय च क्षयनाय च क्षयनाय क्षयनाय च नमो नमश्च क्षयनाय क्षयनाय च नमः नमो नमश्च नमः कपर्दिने कपर्दिने नमस्ते नमः कपर्दिने कपर्दिने कपर्दिने
कपर्दिने नमो नमः कपर्दिने च कपर्दिने नमो नमः कपर्दिने च कपर्दिने कपर्दिने च पुलस्तये पुलस्तये च कपर्दिने कपर्दिने च पुलस्तये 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 च पुलस्तये च पुलस्तये च पुलस्तये च पुलस्तये पुलस्तये च नमो नमश्च पुलस्तये पुलस्तये च नमः नमो गोष्ठ्याय गोष्ठ्याय नमश्च नमो गोष्ठ्याय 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 नमो नमो गोष्ठ्याय च गोष्ठ्याय नमो नमो गोष्ठ्याय च गोष्ठ्याय च गोष्ठ्याय गोष्ठ्याय च गृह्याय गृह्याय च गोष्ठ्याय गोष्ठ्याय च गृह्याय गोष्ठ्याय गृह्याय गृह्याय च गृह्याय च गृह्याय च गृह्याय च गृह्याय गृह्याय च नमो नमश्च गृह्याय गृह्याय च नमः नमश्च नमस्तल्प्याय तल्प्याय नमश्च नमस्तल्प्याय तल्प्याय तल्प्याय नमो नमस्तल्प्याय च तल्प्याय नमो नमस्तल्प्याय च तल्प्याय च तल्प्याय तल्प्याय च गेह्याय गेह्याय च तल्प्याय तल्प्याय च गेह्याय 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 च गेह्याय च गेह्याय च गेह्याय च गेह्याय च गेह्याय गेह्याय च नमो नमश्च गेह्याय गेह्याय च नमः नमश्च नमः काट्याय काट्याय नमश्च नमः काट्याय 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 नमो नमः काट्याय च काट्याय नमो नमः काट्याय च काट्याय च काट्याय काट्याय च गह्वरेष्ठाय गह्वरेष्ठाय च काट्याय काट्याय च गह्वरेष्ठाय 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 च गह्वरेष्ठाय च गह्वरेष्ठाय च गह्वरेष्ठाय च गह्वरेष्ठाय च गह्वरेष्ठाय गह्वरेष्ठाय च नमो नमश्च गह्वरेष्ठाय गह्वरेष्ठाय च नमः गह्वरेष्ठाय गह्वरेष्ठाय नमश्च नमो हृदयाय हृदयाय नमश्च नमो हृदयाय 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 नमो नमो हृदयाय च हृदयाय नमो नमो हृदयाय च हृदयाय हृदयाय च निवेश्याय निवेश्याय च हृदयाय हृदयाय च निवेश्याय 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 च निवेश्याय च निवेश्याय च निवेश्याय च निवेश्याय च निवेश्याय निवेश्याय च नमो नमश्च निवेश्याय निवेश्याय च नमः निवेश्यायेति निवेश्याय नमश्च नमः पागुं सव्याय पागुं सव्याय नमश्च नमः पागुं सव्याय पागुं सव्याय पागुं सव्याय नमो नमः पागुं सव्याय च पागुं सव्याय नमो नमः पागुं सव्याय च सव्याय च पागुं सव्याय पागुं सव्याय च रजस्याय रजस्याय च पागुं सव्याय पागुं सव्याय च रजस्याय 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 च रजस्याय च रजस्याय च रजस्याय च रजस्याय रजस्याय च नमो नमश्च रजस्याय रजस्याय च नमः नमो नमश्च नमः शुष्याय शुष्याय नमश्च नमः शुष्याय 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 नमो नमः शुष्याय च शुष्याय नमो नमः शुष्याय च शुष्याय च शुष्याय शुष्याय च हरित्याय हरित्याय च शुष्याय शुष्याय च हरित्याय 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 च हरित्याय च हरित्याय च हरित्याय च हरित्याय च हरित्याय हरित्याय च नमो नमश्च हरित्याय हरित्याय च नमः नमश्च नमो लोप्याय लोप्याय नमश्च नमो लोप्याय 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 नमो नमो लोप्याय च लोप्याय नमो नमो लोप्याय च लोप्याय च लोप्याय लोप्याय च लप्याय लप्याय च लोप्याय लोप्याय च लप्याय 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 च लप्याय च लप्याय च लप्याय च लप्याय च लप्याय लप्याय च नमो नमश्च लप्याय लप्याय च नमः नमश्च नम ऊर्व्याय ऊर्व्याय नमश्च नम ऊर्व्याय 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 नमो नमः ऊर्व्याय च चोर्व्याय नमो नमः ऊर्व्याय च ऊर्व्याय च चोर्व्याय ऊर्व्याय च सूर्याय सूर्याय चोर्व्याय ऊर्व्याय च सूर्याय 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 च सूर्याय च सूर्याय च सूर्याय च सूर्याय च सूर्याय सूर्याय च नमो नमश्च सूर्याय सूर्याय च नमः नमश्च नमः पर्ण्याय पर्ण्याय नमश्च नमः पर्ण्याय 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 नमो नमः पर्ण्याय च पर्ण्याय नमो नमः पर्ण्याय च पर्ण्याय पर्ण्याय च वर्णसद्याय वर्णसद्याय च पर्ण्याय पर्ण्याय च वर्णसद्याय वर्णसद्याय
पर्णशत्याय च पर्णशत्याय च पर्णशत्याय च पर्णशत्याय च सत्याय च पर्णसत्याय पर्णसत्याय च नमो नमश्च पर्णसत्याय पर्णसत्याय च नमः सत्याय च पर्णशत्याय नमश्च नमो पगुरमाणाय पगुरमाणाय नमश्च नमो पगुरमाणाय पगुरमाणाय नमो नमः पगुरमाणाय च पगुरमाणाय नमो नमः पगुरमाणाय च पगुरमाणाय च पगुरमाणाय पगुरमाणाय च भिक्षते भिक्षते च पगुरमाणाय पगुरमाणाय च भिक्षते पगुरमाणायेत्यप गुरमाणाय भिक्षते भिक्षते च भिक्षते च भिक्षते च भिक्षते च भिक्षते भिक्षते च नमो नमश्च भिक्षते भिक्षते च नमः भिक्षते इत्यभिक्षते नमश्च च नम आक्षिदत आक्षिदते नमश्च च नम आक्षिदते आक्षिदत आक्षिदते नमो नम आक्षिदते च चाक्षिदते नमो नम आक्षिदते च आक्षिदते च चाक्षिदत आक्षिदते च प्रक्षिदते प्रक्षिदते चाक्षिदत आक्षिदते च प्रक्षिदते आक्षिदते विद्याक्षिदते प्रक्षिदते प्रक्षिदते च प्रक्षिदते च प्रक्षिदते च प्रक्षिदते च प्रक्षिदते प्रक्षिदते च नमो नमश्च प्रक्षिदते प्रक्षिदते च नमः प्रक्षिदते इति प्रक्षिदते नमश्च च नमो भो नमश्च च नमो वः नमो नमो वह्किरिके झक्किरिके झो भो नमो नमो वह्किरिके झः किरिके झो भो वह्किरिके झो देवानां देवानां किरिके झो भो वह्किरिके झो देवानां झो देवानां देवानां किरिके झक्किरिके झो देवानां हृदये झो देवानां किरिके झक्किरिके झो देवानां हृदये झः विक्षीणके विक्षीणके नमो हृदये नमो विक्षीणके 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 नमो नमो विक्षीणके नमो नमो विक्षीणके नमो नमो नमः नमो नमो विक्षीणके विक्षीणके नमो विचिन्वत्के विचिन्वत्के नमो विक्षीणके विक्षीणके नमो विचिन्वत्के क्षीणके विचिन्वत्के विचिन्वत्के नमो नमो विचिन्वत्के नमो नमो विचिन्वत्के नमो नमो विचिन्वत्के नमः नमो नमो विचिन्वत्के विचिन्वत्के नमः आनिर्हते आनिर्हते नमः विचिन्वत्के विचिन्वत्के नमः आनिर्हते चिन्वत्केभ्यः नमो नमः आमीवत्केभ्यः अन्धसस्पते सरस्वते पतेऽन्धसो अन्धसस्पते दरिद्रत्पतेऽन्धसो अन्धसस्पते दरिद्रत्पते पते दरिद्रं नीललोहित दरिद्रत्पते पते दरिद्रं नीललोहित दरिद्रं नीललोहिते नीललोहितामेषां पुरुषाणामेषां पुरुषाणामेषां पशूनामेषां पुरुषाणामेषां पशूनामेषां मामा पशूनामेषां पशूनां मा भैर्मा पशूनां मा भैर्मा भैर्मा
Aromo Aroma Romo Aro Yesham Mo Aro Yesham Esham Mo Eshan King Esham Mo Eshan Kim Mo Idimo Eshan King Esham Eshan King Chana Chana Kim Esham Eshan King Chana Chana King Chana Mamada Mamachana King Chana Mamata Mamada Mamachana Chana Mamata Mamadikya Mamate Yate Rudra Rudra Te Yate Rudra Rudra De Rudra Shiva Shiva Rudra De Rudra Shiva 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 Rudra Rudra Shiva Tanos Tanos Shiva Rudra Rudra Shiva Tanos Shiva Tanos Tanos Shiva Shiva Tanos Shiva Shiva Tanos Shiva Shiva Tanos Shiva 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 Tanos Tanos Shiva Vishwaha Bhetaji Vishwaha Bhetaji Shiva Tanos Tanos Shiva Vishwaha Bhetaji Shiva Vishwaha Bhetaji Vishwaha Bhetaji Shiva Shiva Vishwaha Bhetaji Vishwaha Bhetaji Vishwaha Bhetaji Shiva Rudrasya Rudrasya Shiva Shiva Rudrasya Bhetaji Bhetaji Rudrasya Shiva Shiva Rudrasya Bhetaji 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 Rudrasya Rudrasya Bhetaji Taya Taya Bhetaji Rudrasya Rudrasya Bhetaji Taya Taya Bhetaji Bhetaji Taya No Nastaya Bhetaji Bhetaji Taya No Nastaya Taya No Mrida Mrida Nastaya Taya No Mrida No Mrida Jivase Jivase Mrida No Mrida Jivase Jivase Mrida Mrida Jivase Jivase Rudraja Rudraja Ma Vimagam Rudraja Tapase Tapase Rudraja Ma Vimagam Rudraja Tapase Tapase Rudraja Rudraja Tapase Kapardine Kapardine Tapase Rudraja Rudraja Tapase Kapardine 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 Tapase Tapase Kapardine Kshagadvi Raja Kshagadvi Raja Kapardine Tapase Tapase Kapardine Kshagadvi Raja Kshagadvi Raja Kshagadvi Raja Kapardine Kapardine Kshagadvi Raja Kshagadvi Raja Kapardine Kapardine Kshagadvi Raja Kshagadvi Raja Kshagadvi Raja Kshagadvi Raja Prabharamahe Bharamahe Kshagadvi Raja Prabharamahe Kshagadvi Raja Kshagadvi Raja Bharamahe Prabharamahe Matim Bharamahe Prabharamahe Matim Bharamahe Matim Bharamahe Matim Matim Yatha no Yatha Nashagam Shanno Yatha Nasham Nashagam Shanno Nashama Sadasachanno Nashama Samasachagam Samasadipade Dipade Asachagam Samasadipade Dipade Asadasadipade Chatushpade Dipade Asadasadipade Chatushpade Chatushpade Dipade Chatushpade Vishwam Chatushpade Dipade Chatushpade Vishwam Vishwam Chatushpade Vishwam Pushtam Vishwam Chatushpade Vishwam Pushtam Vishwam Pushtam Pushtam Grame Pushtam Vishwam Pushtam Grame Pushtam Grame Asmin Grame Pushtam Grame Asmin Grame Asmin Manaduram Asmin Grame Asmin Manaduram Asmin Manaduram Manaduram Mridano Rudra Rudrano Mridano Rudra Rudrota Rudrota Majo Mayaskrithi Kshagadvi Raja Krithi Kshagadvi Raja Namasa Kshagadvi Raja Krithi Kshagadvi Raja Namasa Kshagadvi Raja Namasa Vidhema Namasa Kshagadvi Raja Namasa Vidhema Kshagadvi Raja Namasa Vidhema Namasa Vidhema Te Vidhema Namasa Vidhema Te Shagam Sanyadyachancha Sanyadyachancha Manascha Manuraya Jaya Manascha Manuraya Jaya
गज आगजे मनर्मनरागजे पिता पिता गजे मनर्मनरागजे पिता यजे पिता पिता यज आयजे पिता तत्तत् पिता यज आयजे पिता तत् तत्तत् पिता पिता तदश्यामा श्याम तत्पिता पिता तदश्यामा श्यामा श्याम तत्तदश्याम तमतमा श्याम तत्तदश्याम तमा श्याम तव तवा श्यामा श्याम तव रुद्र रुद्र तवा श्यामा श्याम तव रुद्र रुद्र तव तव रुद्र प्रणीतो प्रणीतो रुद्र तव तव रुद्र प्रणीतो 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 रुद्र रुद्र प्रणीतो प्रणीता विजय प्रणीतो मानो नो मानो महान्तम् महान्तम् नो मानो महान्तम् महान्तं महान्तं न महान्तमुतोत महान्तं न महान्तमुत महान्तमुत मामोत महान्तम् महान्तमुतमा मामोतोतमान न मोतोतमानः नो मानो अर्धकमर्धकम् नो मानो अर्धकम् अर्धकमर्धकम् न अर्धकम् मार्धकम् न अर्धकम् मार्धकमर्धकम् मानो नो मार्धकमर्धकम् मानः मुक्षन्तमुक्षन्तम् न मुक्षन्तमुक्षन्तम् न मुक्षन्तमुतोक्षन्तम् न मुक्षन्तमुत क्षन्तमुक्षन्तमुत मामोतोक्षन्तमुक्षन्तमुत मोतोतमानो न मोतोतमानः मानवक्षितमक्षितम् न मानवक्षितम् क्षितमुक्षितम् न मुक्षितम् क्षितमित्यक्षितम् मानो न मानवधेर्वधेर्नो मानवधी नावधेः पितरम् पितरम् वधेर्नावधेः पितरम् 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 वधेर्वधेः पितरम् मा पितरम् वधेर्वधेः पितरम् मा पितरम् पितरम् मोतोतमा पितरम् पितरम् मोता मातरम् मातरमुतमा मोत मातरम् मातरम् मातरमुदोत मातरम् प्रियाः प्रिया मातरमुदोत मातरम् प्रियाः प्रियाः प्रिया मातरम् मातरम् प्रिया मा प्रिया मातरम् मातरम् प्रिया मा प्रियाः प्रियामानो नो मा प्रियाः प्रियामानः नो मानस्तनुवस्तनुवो नो मानस्तनुवः स्तनवानानस्तनवा रुद्ररुद्रतनवानानस्तनवा रुद्रा रुद्रतनुवस्तनुवो रुद्ररीरुषो रीरुषो रुद्रतनुवस्तनुवो रुद्ररीरुषः रीरुषो रुद्ररुद्ररीरुषः मानस्तोके तोके नो मानस्तोके तोके नस्तोके तनये तनये तोके नस्तोके तनये तनये तोके तोके तनये मा तनये तोके तोके तनये मा तनये तनये मानो नो मा तनये तनये मानः आयुष्यायुषि नो आयुषि आयुष्यायुषि नो न आयुषि मायुषि नो न आयुषि मायुष्यायुषि मानो न आयुष्यायुषि मानः नो नो गोष गोष नो नो गोष गोष नो गोष मा गोष नो गोष मा गोष गोष मानो नो गोष गोष मानः नो अश्वेष्वेषु नो नो अश्वेषु अश्वेष नो अश्वेष रीरुषो रीरुषो अश्वेष नो अश्वेषु रीरुषः रीरुषो अश्वेष्वेषु रीरुषः इति रीरुषः वीरान् वीरान् मानो नो मा वीरान् वीरान् मानः नो मानो रुद्र रुद्र नो मानो रुद्र रुद्र नो रुद्र भामितो भामितो रुद्र नो रुद्र भामितः भामितो रुद्र रुद्र भामितो वधेर्वधेर्भामितो रुद्र रुद्र भामितो वधी भामितो वधेर्वधेर्भामितो भामितो वधेर् हविष्मन्तो हविष्मन्तो वधेर्भामितो भामितो वधेर् हविष्मन्तः हविष्मन्तो हविष्मन्तो वधेर्वधेर् हविष्मन्तो नमसा नमसा हविष्मन्तो वधेर्वधेर् हविष्मन्तो नमसा हविष्मन्तो नमसा नमसा हविष्मन्तो हविष्मन्तो नमसा विधेम विधेम नमसा हविष्मन्तो हविष्मन्तो नमसा विधेम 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 नमसा नमसा विधेम ते ते विधेम नमसा नमसा विधेम ते विधेम विधेम आरात्ते आराधारात्ते गोघ्ने गोघ्ने आराधारात्ते गोघ्ने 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 ते ते गोघ्न उतोत गोघ्ने ते ते गोघ्न उता उत गोघ्ने गोघ्न उत पौरुषघ्ने पौरुषघ्न उत गोघ्ने गोघ्न उत पौरुषघ्ने गोघ्न
क्षयद्वीराजपुरुषघ्ने क्षयद्वीराज क्षयद्वीराजपुरुषघ्नमुतोदपुरुषघ्ने क्षयद्वीराज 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 पूरुषघ्ने पूरुषघ्ने क्षयद्वीराज सुम्नगं सुम्नं क्षयद्वीराज पूरुषघ्ने पूरुषघ्ने क्षयद्वीराज सुम्नं पूरुषघ्ने क्षयद्वीराज सुम्नगं सुम्नं क्षयद्वीराज क्षयद्वीराज सुम्नमस्मे अस्मे सुम्नं क्षयद्वीराज क्षयद्वीराज सुम्नमस्मे अस्मे अस्मे सुम्नगं सुम्नमस्मे ते ते अस्मे सुम्नगं सुम्नमस्मे ते अस्मे अस्मे ते अस्तु ते अस्मे अस्मे ते अस्तु इत्यस्मे अस्तु ते अस्तु रक्ष रक्षा जनश्च रक्ष रक्षा जनः अध्यधिनश्च जन अधि अध्यधिनो न अधिचाधिनो न अधिचाध्यधि च नाध्यधि च देव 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 च देव ब्रूहि ब्रूहि देव च देव ब्रूहि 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 देव देव ब्रूह्यथा ब्रूहि देव देव ब्रूह्यथा ब्रूह्यथा ब्रूहि ब्रूह्यथा ब्रूहि ब्रूह्यथा शर्म शर्म नश्च जनः शर्म शर्म यच्छ यच्छ शर्म शर्म यच्छ यच्छ शर्म शर्म यच्छ द्विवरः द्विवरः यच्छ शर्म शर्म यच्छ द्विवरः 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 यच्छ यच्छ द्विवरः द्विवरः इति द्विवरः श्रुतज्ञ श्रुतज्ञ स्तुहि स्तुहि श्रुतं गर्तसदं गर्तसदज्ञ श्रुतज्ञ स्तुहि स्तुहि श्रुतं गर्तसदं श्रुतज्ञ श्रुतज्ञ श्रुतं गर्तसदं युवानं युवानं गर्तसदज्ञ श्रुतज्ञ श्रुतं गर्तसदं युवानं युवानं गर्तसदं गर्तसदं युवानं मृगं मृगं युवानं गर्तसदं गर्तसदं युवानं मृगं गर्तसदमिति गर्तसदं युवानं मृगं मृगं युवानं युवानं मृगन्नन मृगं युवानं युवानं मृगन्न मृगं मृगन्न भीमं भीमन्न मृगं मृगन्न भीमं भीमं भीमन्नन भीममपहत्रमपहत्रं भीमन्नन भीममपहत्रं भीममपहत्रमपहत्रं भीमं भीममपहत्रमुग्रमुग्रमपहत्रं भीमं भीममपहत्रमुग्रमुग्रमित्युग्र चरित्रे चरित्रे मृड मृडा चरित्रे रुद्र रुद्र चरित्रे मृड मृडा चरित्रे रुद्र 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 चरित्रे चरित्रे रुद्रस्तवानस्तवानो रुद्र चरित्रे चरित्रे रुद्रस्तवानः स्तवानस्तवानो रुद्र रुद्रस्तवानो अन्यमन्यज्ञस्तवानो रुद्र रुद्रस्तवानो स्तवानो अन्यमन्यज्ञस्तवानस्तवानो अन्यन्ते ते अन्यज्ञस्तवानस्तवानो अन्यन्ते अन्यन्ते ते अन्यमन्यन्ते अस्मदस्मत्ते अन्यमन्यन्ते अस्मते अस्मदस्मत्ते ते अस्मन्निन्यस्मत्ते ते अस्मन्नि अस्मन्निन्यस्मदस्मन्निव बन्तो बन्तो न्यस्मदस्मन्निव बन्तो बन्तो निनिव बन्तो सेनाः सेनाव बन्तो निनिव बन्तो सेनाः सेनाः सेनाव बन्तो बन्तो सेनाः सेना इति सेनाः नः परिपरिणो रुद्रस्य रुद्रस्य नः परिपरिणो रुद्रस्य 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 नो रुद्रस्य हेतिर्हेति रुद्रस्य नो रुद्रस्य हेतिः हेतिर्हेति रुद्रस्य रुद्रस्य हेतर्प्रणक्तो वृणक्तो हेति रुद्रस्य रुद्रस्य हेतर्प्रणक्तो हेतर्प्रणक्तो वृणक्तो हेतिर्हेतर्प्रणक्तो परिपरिवृणक्तो हेतिर्हेतर्प्रणक्तो परिपरिवृणक्तो वृणक्तो परित्वेषस्य त्वेषस्य परिवृणक्तो वृणक्तो परित्वेषस्य त्वेषस्य त्वेषस्य परिपरित्वेषस्य दुर्मतिर्दुर्मतिस्त्वेषस्य परिपरित्वेषस्य दुर्मतिः दुर्मतिर्दुर्मतिस्त्वेषस्य त्वेषस्य दुर्मतिरघायो रघायोर्दुर्मतिस्त्वेषस्य त्वेषस्य दुर्मतिरघायो मतिरघायो रघायो दुर्मतिर्दुर्मतिरघायो घायोरित्यघायो स्थिरा स्थिरा वावस्थिरा मघवद्भ्यो मघवद्भ्यः स्थिरा वावस्थिरा मघवद्भ्यः स्थिरा मघवद्भ्यो मघवद्भ्यः स्थिरा स्थिरा मघवद्भ्यस्तनष्ट